दशकं 13 उदत्य महिमै अतागत कच्चिदधिज्यदन्वा मुनिं निषादः सहसा जगाद त्वं सत्यवाग्ब्रूहि मुने त्वया किं दृष्टः किटिस्साय कवित्तदेहः दृष्टस्त्वया चेद्वदसूकरक्व कथो न वा दृश्यत किं मुनीन्द्रः अहं निषाद खलु वन्यवृत्तिर्ममास्ति दारादिकपोष्यवर्गः श्रुत्वा निषादस्य वचो मुनिः स तूष्णीं स्थितश्चिन्तयति स्म गाढं वदामि किं दृष्ट इतीर्यते चेत् हन्यादयं तं मम चाप्यगं स्यात् सत्यं नरं रक्षति रक्षितं चेत् असत्यवक्ता नरकं व्रजे च सत्यं हि सत्यं सदयं न किञ्चित् सत्यं कृपाशून्यमिदं मतं मे एवं मुने चिन्तयत स्वकार्यव्यग्रो निषादः पुनरेव मूचे दृष्टस्त्वया किं स किटिर्न किं वा दृष्टः स शीघ्रं कथयात्र सद्यं मुनिस्तमाहात्र पुनः पुनः किं निषाद मां पृच्छसि मोहमग्नः पश्यन्न भाषेत न च ब्रुवानः पश्येदलं वाग्भिरवेहि सत्यम् उन्मादिनो जल्पनमेददेवं मत्वा निषादः सहसा जगाम नासत्यमुक्तं मुनिना न कोलो हतश्च सर्वं तव देवि लीलाः द्रष्टा परं ब्रह्म तदेव च स्यात् इति श्रुतिप्राह न भाषते सः सदा ब्रुवानस्तु न पश्यति तम् अयं हि सत्यव्रतवाक्यसारः भूयः ससारस्वत बीजमन्त्रं चिरं जपन्ज्ञाननिधिः कविश्च वाल्मीकिवत् सर्वदिशि प्रसिद्धो बभूव बन्धून् समतर्पयश्च स्मृता नता देवी सुपूजिता वा श्रुता नुता वा खलु वन्दिता वा ददासि नित्यं हितमाश्रितेभ्यः कृपार्त्रचित्ते सततं नमस्ते। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।